श्रीरामहृदयस्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात् परात्मनाम्। आकाशस्य यथा वेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तदवच्छन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्धवञ्चिन्न चैन्त्यमेकं पूर्णमतापरम् आभासस्वत्परं बिम्बभूतमेवं त्रिधाचितिः साभासबुद्धेः कर्तृत्वमविच्छिन्ने विकारिणि साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुद्धैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्बह्न विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च सभासस्याहमस्तथा ऐक्यगानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विजाय मद्भक्तो भावोऽयपपद्यते मुद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यतां न ज्ञानं च मोक्षः स्था जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानद मद्भक्तिहीनाय शताय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम्।